श्रीरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिश्शान्तिश्शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् हृतम् वच्मि सत्यम् वच्मि अमत्वम् वा अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवमष्टात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् माम् मजस्त्वञ्जन्मजः मामानन्दमजस्त्वम् ब्रह्ममजः त्वम् तत्तिदानन्दात्मतेजोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि पुञ्ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् त्वत्तो जायते सर्वम् जगदिदम् त्वत्तस्तिष्ठति सर्वम् जगदिदम् त्वजिगदमेष्यति सर्वम् जगदिदम् त्वयि प्रत्येते भूमिरापो नलो निलो नभः त्वम् चत्वारि वा आत्मदानि त्वम् गुणत्र जातीतः त्वम् अवस्थात्र जातीतः त्वम् देहत्र जातीतः त्वम् कालत्र जातीतः त्वम् मूलाधारे स्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनो ध्यायन्ति नित्यम् त्वम् ब्रह्मास्त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्नस्त्वम् वाजस्त्वम् सोऽर्जस्त्वम् त्वम् ब्रह्मभोद्भुवः सुभरो जगादीन् पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् पारेण रुद्धम् एतत्तव मनुस्वरूपम् सुकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नाभः सन्धानम् सगुंहिता सन्धिः वृषा गणेश विद्या गणक ऋषिः दुर्गायत्रे छन्दः श्रीमन्महागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताद विद्महे वक्रतुण्डाद धीमहि तन्नो दन्तः प्रचोदयात् एकदन्तम् चतुर्हस्तम् पाशमङ्कुशधारिणम् रदन्तवरदम् हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुबोधितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च सुष्ट्यादौ प्रकृतेः पुरुषात्परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तु लम्बोदराजैकदन्ताय शिवसुताय श्रीवरदमूर्तये नमः भद्रम् कर्णेभिः शृणु दामदेवाः भद्रम् पश्येमाक्षभिर्यजत्राः चिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः।